ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य प्रकरणस्य इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु अपत्याधिकारप्रकरणे भवामः। अस्य प्रकरणस्य अस्माकं क्रमे अस्माभिः 38 पाठः गतपाठः पठितः। तस्मिन् 38 पाठे वयं सर्वादौ तत्र कौसल्यकार्मार्याभ्यां च इति सूत्रं पठितवन्तः। तस्य सूत्रस्य क्रमशः तत्र उदाहरणद्वयं दृष्टं। कोसलस्यापत्यं कौसल्यायनिः इति, कर्मारस्यापत्यं कार्मार्यायणिः इति। ततः वार्तिकं तत्र पठितं छागवृषयोरपि इति। छाग्यायनिः वार्ष्यायणिः इत्यादीनि उदाहरणानि साधितानि। तदनन्तरं सूत्रं पठितम् अणोन्त्वचः इति। अण्णन्तात् तत्रापि द्व्यचः अण्णन्तात् अपत्ये फिङ् इति प्रत्ययः भवति। कार्यायणिः इति रूपं साधितं। ततः प्रत्युदाहरणानि तत्र दृष्टानि। किञ्च त्यदादीनां फिङ् वा वाच्यः इति एकं वार्तिकमपि तत्र अस्माभिः पठितम्। त्यादायनिः त्यादः इत्यादीनि उदाहरणानि पठितानि। वार्तिकमिदं प्रक्षिप्तम् इति व्याख्यातुः तत्र अस्माभिः वचनमपि पठितं। तदुत्तरम् अस्माभिः सूत्रं पठितं उदीचां वृद्धादगोत्रात् इति। नाम वृद्धसंज्ञकात् शब्दात् उदीचां मते अपि च सः वृद्धसंज्ञकः अगोत्रसंज्ञकोऽपि स्यात्। नाम गोत्रप्रत्ययान्तता तस्य न स्यात्। तादृशात् फिङ् इति प्रत्ययः भवति। अतः आम्रगुप्तायनिः इति रूपं साधितं। पक्षे तत्र प्राचां मते तु आम्रगुप्तिः इत्येव भवति इत्यपि अस्माभिः तत्र रूपस्य सिद्धिः कृता। तदनन्तरं सूत्रं पठितं वाकिनादीनां कुक्चा इति। तत्र वाकिनादिगणे पठितः यः शब्दः तद्गणे पठितेभ्यः शब्देभ्यः फिङ् प्रत्ययः भवति। अपि च प्रकृतिः या अस्ति तेषां शब्दानां तस्याः कुगागमः भवति। नाम प्रातिपदिकस्य कुगागमः अपि भवति इति। वाकिनकायनिः इति फिञः कुकः च पक्षे रूपं भवति। उदीचां मते इदं, प्राचां मते तु तत्र ञ एव भवति। अतः वाकिनिः इत्येव तत्र रूपं सिद्धं भवति इति। एतावान् विषयः अस्माभिः गतपाठे पठितः। व्याख्यायाः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थमासीत्। तथा च वाकिनादिभ्यः फिङ् वा स्यात् प्रकृतीनां कुगागमश्चेति फलितम् एवम्। इदानीं तावत् अपत्याधिकारप्रकरणस्यास्य 39 पाठः भवति आरब्धः। समीचीनम्। अस्मिन् 39 पाठे अस्माभिः इदानीम् अग्रिमं सूत्रं पठिष्यते। पुत्रान्तादन्यतरस्याम् इति। तत्र सूत्रस्य आदौ पदच्छेदः द्रष्टव्यः।
अष्टाध्यायीक्रमे अपि साक्षात् वाकिनादीनां कुक्च इति सूत्रानन्तरमेव, नाम तत् सूत्रसमनन्तरमेव इदं सूत्रं पठितं भवति, पुत्रान्तादन्यतरस्याम् इति। समीचीनं। तत्र प्रथमं पदं भवति पुत्रात्, पञ्चमी विभक्तेः, नैव, पुत्रान्तात् इति प्रथमं पदं भवति। तच्च पञ्चमी विभक्तेः एकवचनान्तं भवति। ततः अन्यतरस्याम् इति सप्तमी विभक्तिप्रतिरूपकम् अव्ययं भवति। पुत्रः अन्ते यस्य सः पुत्रान्तः इति। तस्मात् पुत्रान्तात् एवं रीत्या बहुव्रीहिः तत्र ज्ञातव्यः। समीचीनं। प्रकृते वाकिनादीनां कुक् च इत्यस्मात् कुक् उदीचां वृद्धादगोत्रात् इति सूत्रं, तिकादिभ्यः फिङ् इत्यतः फिङ्, तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वमपि अनुवर्तते। अत्र व्याख्यात्रा तु व्याख्यानादिकं किमपि न कृतं, नाम विषयः एषः स्फुटः एव अस्ति इति कृत्वा तत्र लिखितवान् सः स्पष्टम् इति। नाम अयं विषयः अस्माकं स्पष्टतां गतः इति। ततः परन्तु अस्माभिः तु विषयः व्याख्यातव्यः खलु। मूलस्य एकमपि शब्दम् अपरित्यज्य ग्रन्थस्य वा व्याख्यायाः वा वयं पठन्तः स्मः इति अस्माकम् अस्य पाठ्यक्रमस्य अध्ययने अस्ति कश्चन विशेषः। सः विषयः सरलो वा भवतु, जटिलो वा भवतु। भवतु नाम मूले पश्यन्तु किमुक्तम्, अस्माद्वा भिन् सिद्धः इति। नाम पुत्रान्तात् वा अर्थात् अन्यतरस्याम् इत्युक्तं खलु। नाम विकल्पेन फिञ् इति प्रत्ययः सिद्धः, नाम फिञ् इति प्रत्ययस्य सिद्धिः भवति इति। समीचीनं। तस्मिन् परे पुत्रान्तस्य वा कुग् विधीयते, कार्यद्वयं। फिञ् प्रत्ययः भवति यस्मिन् पक्षे, नाम फिञ् प्रत्ययः विकल्पेन भवति। समीचीनं। पुनश्च पुत्रान्तस्य कुगपि अत्र विकल्पेन भवति। उभयोः विकल्पः, फिञ् प्रत्ययस्यापि विकल्पः, कुगागमस्यापि विकल्पः। नाम अत्र रूपत्रयं सम्पत्स्यते। एकस्मिन् प्रयोगे तत्र फिञ् प्रत्ययः अपि भविष्यति, प्रकृतेः कुगागमः अपि भविष्यति। अपरत्र केवलः फिञ् प्रत्ययः एव भविष्यति, कुगागमः न भविष्यति प्रकृतेः। प्रकृतिश्च अत्र पुत्रान्ता भविष्यति इत्यपि स्मर्तव्यं। समीचीनं। तृतीयं रूपं तु प्राचां मते भविष्यति, यत्र फिञ् अपि नास्ति, कुगपि नास्ति। अतः प्रथमं रूपं पश्यन्तु, गार्गीपुत्रिकायणिः इति। एवं तर्हि तत्र प्रथमस्य रूपस्य सिद्धिवेलायां पुत्रान्तशब्दः अत्र ग्राह्यः। कः? गार्गीपुत्र इति। गार्गीपुत्रस्य अपत्यम् इत्यस्मिन् अर्थे अत्र प्राचां मते तत्र फिञ् प्रत्ययः भविष्यति, परन्तु अत्र गार्गीपुत्र इति न, गर्गपुत्र नैव, गार्गीपुत्र इत्येव ग्राह्यम्। एवं खलु। मूलशब्दः
पुत्रः इति गृहीतश्चेत् तर्हि प्रकृते सत्यं ग्राह्यः एव खलु। यतः वृद्धादगोत्रात् इति अनुवर्तते, तस्य पुत्रान्तस्य वृद्धत्वमपि खलु अपेक्षितं, वा न वा? वृद्धत्वं तदैव लप्स्यते यदि आदिवर्णः तत्र वृद्धिवर्णः भविष्यति। वृद्धिर्यस्याचामादिस्तद्वृद्धम् इत्यनेन सः वृद्धिवर्णः लप्स्यते, ततः तस्य वृद्धसंज्ञा सम्पन्ना भविष्यति। वृद्धिर्यस्याचामादिस्तद्वृद्धम् इत्यनेन ततः अस्मात् भीः प्रत्ययः भविष्यति। परन्तु अत्र एकः परिष्कारः यः मम बुद्धौ आगतः अस्ति, द्रष्टव्यश्च, नाम लेखनसम्बद्धः परिष्कारः, अन्यत् किमपि नास्ति। मम मोतिलाल् बनारसीदास् प्रकाशने गार्गीपुत्री इति जातं वर्तते प्रथमे उदाहरणे, अवधानेन पश्यन्तु। तत्र त्रि इति न भवेत्, त्र इत्येव भवेत्। अतः तम् इकारं ततः मार्जयन्तु भवन्तः। अत्र इकारः न कथमपि लभ्यते, भवन्तः स्वयमेव ज्ञास्यन्ति च यदा अस्माभिः अत्र प्रक्रियानिर्वाहः करिष्यते, एवं किल। तर्हि गार्गीपुत्रस्य अपत्यम् इति विग्रहः अस्माभिः करिष्यते, समीचीनं। तर्हि तदेव उदीचां वृद्धादगोत्रात् इत्यनेन यः भीः प्रत्ययः विहितः सः अत्र विकल्पयिष्यते, नाम एकत्रैव भीः प्रत्ययः भविष्यति। का स्थितिः जाता? गार्गीपुत्र भीः, समीचीनं। प्रकृतेः कुगागमः अपि भविष्यति। गार्गीपुत्रक् भीः, पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः। गार्गीपुत्रक् फि आयनादेशः। गार्गीपुत्रक् आयनि, गार्गीपुत्रकायनि। पुत्र इति शब्दे विद्यमानं रेफं निमित्तं मत्वा ततः नैमित्तिकस्य नकारस्य अणत्वम् अट्कुप्वाङ्नं व्यवायेऽपि इत्यनेन भवति। अतः गार्गीपुत्रकायणिः इति एकं रूपम् अत्र सिद्धं भवति इत्यर्थः, समीचीनं। ततः द्वितीयं रूपं यत्र कुगागमः न भवति, तत्र गार्गीपुत्रस्य अपत्यं पुमान् गार्गीपुत्रायणिः, केवलम् एतदेव, एवं खलु। कुगागमः न भविष्यति, अन्यत् सर्वं समानं, नास्ति नूतनं कार्यं। गार्गीपुत्रशब्दात् भीः इति प्रत्ययः भवति, अन्यत् तु सर्वं पूर्ववदेव भवति इत्यर्थः, समीचीनम्। अतः इदमपि रूपं सिद्धं भवति। एवञ्च तत्र एकः अयं प्रयोगः सिद्धः भवति, नाम यत्र कुगागमः न भवति। अस्तु, तत्र प्राचां मध्ये तु भीः अपि नास्ति, कुग अपि नास्ति, अतः तृतीयं रूपं तत्र सिद्ध्यति गार्गीपुत्रिः इति। तत्र गार्गीपुत्र इति शब्दात् साक्षात् अदन्तत्वात् इञ प्रत्ययः भविष्यति, अत इञ इत्यनेन, अतः गार्गीपुत्रिः, क्षन्तव्यः, गार्गीपुत्रिः इति रूपं तत्र सिद्धं भवति इति। अतः अवश्यं भवन्तः पुत्रान्तं तादृशं शब्दं पश्यन्ति यस्य वृद्धसंज्ञा अपि अस्ति, तत्र विकल्पेन भियं कुकं च कर्तुं शक्नुवन्ति, उदीचां वृद्धादगोत्रात् इत्यनेन, समीचीनं। यदि पुत्रान्तम् अस्ति परन्तु वृद्धत्वं नास्ति, वृद्धसंज्ञा नास्ति, तर्हि तु सामान्येन अदन्तत्वात् इञ इत्येव प्रत्ययः तत्र विधातव्यः इति बुद्धौ स्थापनीयम्। एतावानेव विशेषः अस्मिन् सूत्रे वर्तते, नान्यत् किमपि, समीचीनं। ततः अग्रिमं सूत्रम् इदानीम् अस्माभिः पठनीयं वर्तते।
अग्रिमं सूत्रं भवति तत्र अष्टाध्याय्यामपि अत्रापि प्राचामवृद्धात्फिन् बहुलम् इति तस्य पदच्छेदः द्रष्टव्यः। प्राचां षष्ठीविभक्तेः बहुवचनान्तः प्रयोगः अथवा बहुवचनान्तम् इदं पदं भवति। अवृद्धात् इति पञ्चमी विभक्तेः एकवचनं भवति। न वृद्धम् अवृद्धं तस्मात् अवृद्धात्। फिन् फिन् इति प्रथमाविभक्तेः एकवचनान्तं भवति। विधीयमानं बहुलं बहुलम् इति प्रथमान्तं भवति। बहून् अर्थान् लाति इति बहुलम् इति जानीमः। तत्र चतुर्धा बहुलं भवति इत्यपि क्वचित् प्रवृत्तिः इत्यादि कारिकया अस्माभिः असकृत्पूर्वं श्रुतं वर्तते। अयं विषयः बहुलविषयः भवतु श्रुतः वर्तते। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समार्थानां प्रथमाद्वा इत्यादिकं सर्वमपि प्रकृते लभ्यते। इदानीं सूत्रार्थः द्रष्टव्यः। मूले सूत्रार्थः ग्रन्थकारेण नैव कृतः। तत्र उच्यते अवृद्धसंज्ञकात् अपत्ये बहुलं फिन् स्यात्। एतावता पूर्वम् उदीजां वृद्धाद् गोत्रात् अथवा पुत्रान्तादन्यतरस्यां तत्र वृद्धसंज्ञकः अपेक्षितः भवति स्म। अवधानं कुर्वन्तु। इदानीम् अवृद्धसंज्ञकः नाम वृद्धसंज्ञकः नापेक्षितः अधुना। अपत्ये नाम अपत्यार्थे गम्यमाने बहुलं नाम बहुलत्वेन फिन् इति प्रत्ययः स्यात् इति उच्यते। सम्यक्। तत्र कथयति प्राचाङ्ग्रहणं पूजार्थम् अपि च पूर्वं फिञ् आसीत् तत्र फिन् अस्ति। अनुबन्धे एव विशेषः वर्तते। तत्र ञित्करणं वर्तते अत्र नित्करणं वर्तते। तेषाम् उदीचां मते फिञ् भवति परन्तु सः वृद्धसंज्ञकादेव भवति। अत्र अवृद्ध नाम वृद्धसंज्ञा यस्य नास्ति तादृशात् शब्दात् अत्र प्रत्ययः भविष्यति। अपि च कुगाद्यागमविषयोऽपि अत्र नास्ति। अस्तु तर्हि कः सूत्रार्थः कृतः? अवृद्धसंज्ञकात् अपत्ये बहुलं फिन् स्यात् प्राचाङ्ग्रहणं पूजार्थं। प्राचाङ्ग्रहणं तु अत्र पूजार्थं क्रियमाणं वर्तते नाम तेषां सम्माननार्थमेव क्रियमाणं वर्तते इति कथयति व्याख्याता। एवं खलु? तत्त्वबोधिन्यामपि प्राचाङ्ग्रहणं पूजार्थम् इति ततः प्रत्युदाहरणानि प्रदत्तानि वर्तन्ते। कुतः पूजार्थं? यतः गतसूत्रादेव अन्यतरस्यामिति अत्र लब्धुं शक्यम्। अतः विकल्पेन एव खलु? नैव सत्यं तन्न बहुलग्रहणसामर्थ्यादेव विकल्पादि सर्वं सिद्ध्यति खलु। अतः प्राचां स्मरणम् अत्र नाम प्रचुरः व्यवहारः अत्र प्राक्षु एव वर्तते। प्राग्देशीयेषु एव वर्तते इति कृत्वा तेषां पूजार्थम् अत्र प्राचामाचार्याणां स्मरणं कृतं वर्तते। कुतः? यतः बहुलम् अस्ति खलु। बहुलम् इत्यस्य च अर्थः विकल्पोऽपि भवति। अतः विकल्पादिसिद्धिस्तु बहुलग्रहणादपि भवति। तथापि प्राचां अत्र ग्रहणं सम्माननार्थमेव इति उच्यते। उदाहरणं किं? ग्लुचुकायनिः। कथयति ग्लुचुकस्य अपत्यम् इति विग्रहः। तर्हि ग्लुचुकस्य अपत्यमिति विग्रहे सति फिन् प्रत्ययः भवति। अत्र आदिवृद्धेः निमित्तं यत्किमपि नास्ति। यतः णित् कित् वा परतः नास्ति। अत्र तु णित् परतः वर्तते। अतः नकारसहितसंज्ञायाम् अत्र फकारस्य आयनादेशे ग्लुचुका
ग्लुचुक आयन ककारोत्तरवर्तिनः अकारस्य लोपः ग्लुचुकायन इ ग्लुचुकायनि सुप्रत्ययः सस्यऋत्विसर्गे सति ग्लुचुकायनिः इति रूपं सिद्ध्यति। अग्रे कथयति अवृद्धात् किं प्रत्युदाहरणं व्याख्याता प्रस्तौति। मूले तु विषयः सर्वोपि सम्पन्नः। अवृद्धात् किं राजदन्तिः राजदन्तस्य अपत्यं पुमान् राजदन्तायनिः न भवति, अपि तु तत्र अदन्तात् ञ इत्येव प्रत्ययः भवति। अतः राजदन्तिः इति तत्र प्रयोगः अस्माभिः ज्ञातव्यः। बहुलग्रहणस्य किं प्रयोजनं यद्यपि मूलेन चर्चितं, परन्तु अयं कथयति व्याख्याता। बहुलग्रहणान्नेह दाक्षिः नाम बहुलग्रहणसामर्थ्यात् अत्र न भवति इति। क्व दाक्षिः इत्यत्र तत्र दक्षस्य अपत्यं पुमान् दक्ष इति शब्दः तत्र अवृद्धसंज्ञकोऽपि वर्तते, समीचीनम्। अतः तत्र दक्षशब्दात् फिञ् न भवति, अन्यथा दाक्षायणिः इति भवति स्म, परन्तु अत्र अत इञ इत्यनेन इञ एव भवति, अतः दाक्षिः इति सिद्ध्यति। बहुलग्रहणसामर्थ्यात् केषुचिदेव रूपेषु दृश्यते अयं भिन् अतः कृत्वा अत्र ग्लुचुकायनिः इत्यादिषु एव भवति। अतः एव क्वचित् प्रवृत्तिः क्वचित् प्रवृत्तिः इति मनसि कृत्य तत्र अस्माभिः समन्वयनं कर्तव्यं भवति। समीचीनम्। इदानीम् एतावानेव विशेषः अस्मिन् सूत्रे आसीत्। अधुना वयम् अग्रिमं सूत्रं प्रति गच्छामः। तत्र अग्रिमं भवति सूत्रम् इत्थम्। मनोर्जातावन्यतौ शुक् च इति। तत्र पदविभागः द्रष्टव्यः। मनोः मनु इति उकारान्तस्य पञ्चमीविभक्तेः एकवचनं भवति। जातौ इति सप्तमीविभक्तेः एकवचनं भवति। अन्यतौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति। शुक् इति प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। समीचीनम्। अतः तत्र समस्तपदं किमपि अस्ति यदि तर्हि विग्रहः द्रष्टव्यः। अन्यतौ इति अस्ति, तत्र सरलः विषयः। अञ्च यत् च अन्यतौ तावदेव, इतरेतरयोगद्वन्द्वः भवति। प्रकृतसूत्रं प्रति अनुवृत्त्यादिकं तु विचारणीयम् अस्ति। यतः तस्यापत्यम् इत्यस्य अनुवर्तनमत्र न भवति। कुतः न भवति? यतः अत्र जात्यर्थे अयं प्रत्ययः अपत्याधिकारस्य मध्ये, अपत्यार्थे नास्ति, तत् स्फुटीभविष्यति विषयः। समर्थानां प्रथमाद्वा इति स्वीकर्तुं शक्यते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् इति एतत् सर्वमपि अत्र स्वीकर्तुं शक्यते अनुवृत्तितया। अर्थः द्रष्टव्यः। तत्र कथयति व्याख्याता। मनुशब्दात् ऐ यत् एतौ प्रत्ययौ स्तः इति। ऐ इति एकः प्रत्ययः, यत् इति च अपरः प्रत्ययः भवति। सम्यक्। कस्मात् शब्दात्? मनुशब्दात्। तयोः परयोः मनुशब्दस्य नाम यदा एतौ परतः भवतः कौ ऐ इति वा यत् इति वा प्रत्ययः, तदा मनु इति यः शब्दः वर्तते तस्य शुगागमः भवति। शुक् तस्य ष इति अवशिष्यते, मूर्धन्यः एषः मनुशब्दस्य। कथयति प्रकृतिप्रत्ययसमुदायेन
जातौ गम्यमानायाम् इत्यर्थः। अतः यदा प्रकृतिप्रत्ययसमुदायेन जातित्वं गम्यमानं भवति तदा तर्हि तत्र उच्यते तदाह समुदायार्थो जातिः। नाम जातिर्नाम का? प्रकृतिसूत्रे समुदायार्थः जातिः इति। नाम कस्मिंश्चित् समुदाये समानरूपेण या तिष्ठति सा जातिः। यत्र नानात्वं न भवति, एकत्वमेव भवति। कथयति नानापत्यग्रहणं नात्रापत्यग्रहणं मया शुद्धमेव पठितम् आसीत्। न अत्र अपत्यग्रहणं सम्बध्यते इति भावः। नाम तस्यापत्यम् इति अत्र सम्बद्धं न भवति। कुतः? सूत्रे विशेषार्थनिर्देशात्। विशिष्टस्य अर्थस्य कस्य अत्र निर्देशः कृतः वर्तते? जातौ इत्यस्य। कथयति अन्यथा मानुषाः इत्यत्र बहुवचने मानुषाः इत्यत्र यञोश्च इति लुक् स्यादिति बोध्यं। नाम यदि अपत्यार्थः एव अत्र स्यात् तर्हि अपत्यार्थे एतौ प्रत्ययौ विहितौ स्यातां कौ ऐम् अपि च यत्। तत्र अञः प्रत्यये पक्षे ञञोश्च इत्यनेन बहुवचने लुक् स्यात्। तेन मानुषाः इति रूपं बहुवचने न स्यात्। बहुवचने मनुषः तत्र मनुः इत्येव प्रयोगः स्यात्। यतः न तु ऐं स्यात् न च तस्य शुक् स्यात्। मानुषः मानुषौ मनुः इति स्यात्, परन्तु बहुवचने मनुः इति प्रयोगः अनिष्टः। मानुषाः इत्येव प्रयोगः अपेक्षितः। अतः अपत्यार्थप्रवृत्तिः अत्र नास्ति। प्रवृत्त्यभावे ञञोश्च इति सूत्रप्रवृत्तिरपि अत्र नास्ति इति बोध्यम्। समीचीनम्। एवञ्च तत्र सूत्रस्य अस्य सिद्धिः इत्थम् अस्माभिः भवति क्षन्तव्यः। अर्थः एवं ज्ञातव्यः भवति। इदानीं रूपसिद्धिः कर्तव्या वर्तते। मानुषः मनुष्यः। मनु इति उकारान्तात् शब्दात् ऐं प्रत्ययमादौ कुर्मः। मनु आदिवृद्धिः मानु मनु इति प्रकृतेश्च शुगागमः। मानुष मानुष सुप्रत्ययः सस्यऋत्वे विसर्गसति मनुषः। मनुषः इति रूपं सिद्ध्यति। द्विवचने मानुषौ, बहुवचने मानुषाः। मानुषः मानुषौ मानुषाः एवं रीत्या अकारान्तपुल्लिङ्गवत् रूपाणि अस्य ज्ञेयानि। उदाहरणान्तरं मनुष्यः। अत्र मनु इत्यस्मात् शब्दात् एतेनैव सूत्रेण जात्यर्थे गम्यमाने यत् इति प्रत्ययः आदिवृद्धि नैव। अत्र निमित्ताभावे आदिवृद्धिरपि न भवति। अतः मनु य प्रकृतेः शुगागमः। मनु ष य मनुष्य। सुप्रत्ययः सस्यऋत्वे विसर्गे सति मनुष्यः इति रूपं सिद्ध्यति। उभयोः अर्थः समानः। नाम पृथिव्यां वसति कश्चन जीववर्गविशेषः यस्य मनुषः अथवा मानुषः, यस्य जातेः मनुष्यः इति व्यवहारः। अतः तस्मिन् अर्थे अत्र एतौ प्रत्ययौ भवतः प्रकृतेश्च शुगागमः भवति। अत्र अपत्यार्थः नास्ति इति तत्र अस्मिन् सूत्रे विद्यमानः विशेषः भवति। इदानीम् अग्रे अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। तच्च सूत्रम् इत्थं भवति। कथम्? तत्र मनोर्जातमयदोषुक्त सत्यम्। अष्टाध्यायीम् अपि पश्यन्तु एकवारम्। इदानीं भवताम् इतोपि बोधः स्यात्। अष्टाध्याय्यां
अग्रे पश्यन्तु, गोत्रसंज्ञाविधायकं सूत्रमस्ति अपत्यं पौत्रप्रभृतिगोत्रं, तत्पूर्वमेव अस्माभिः पठितं वर्तते ग्रन्थकारेण, तद् अस्माकं कृते पूर्वमेव बोधितं वर्तते। तदनन्तरं युवसंज्ञाविधायकं सूत्रत्रयं, जीवतिद्वंशे युवा पठितमस्ति, भ्रातृचज्जायसि पठितमस्ति, वान्यस्मिन् सपिण्डे स्थविरतरे जीवति इत्यपि अस्माभिः पूर्वं पठितम् अस्ति। सम्यक्। अष्टाध्यायीक्रमे इमानि सूत्राणि अत्र पठितानि वर्तन्ते, तावदेव। भवतु। आम्, अष्टाध्यायीक्रमे यदा कश्चन पाठयन् अथवा पठन् भवति तदा आचार्यः तस्य पूर्वमेव स्पष्टतां करोति, यत्र यत्र इतः पूर्वं गोत्रशब्दविवेचनम् अथवा युवशब्दपाठः यत्र यत्र इतः प्राक्तनेषु सूत्रेषु जातः वर्तते तत्र आचार्यः स्वयमेव बोधयति। अग्रे गोत्रसंज्ञा विहिता वर्तते, अतः वयं तां गोत्रसंज्ञाम् अत्र एवं रीत्या ज्ञातुं शक्ष्यामः इति, ज्ञातुं शक्नुमः। अतः अष्टाध्यायीक्रमे इदानीम् आगत्य तत्र एते बोध्यन्ते। तत्र ऋषिः स्वतन्त्रः। सम्यक्। भवतु। ततः अग्रे यत् सूत्रं वर्तते तत् सूत्रम् अधुना अस्माभिः पठनीयम् अस्ति। सूत्रं भवति जनपदशब्दात् क्षत्रियादयम् इति। तत्र उच्यते जनपदशब्दात् इति पञ्चमी विभक्तेः एकवचनं भवति, क्षत्रियात् इत्यपि पञ्चमी विभक्तेः एकवचनं भवति, ऐ इत्यपि इति प्रथमा विभक्तेः एकवचनं भवति। तत्र व्याख्यात्र उच्यते आदौ अनुवृत्त्यादिकं पश्यामः। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा तदनुवर्तते। सम्यक्। तत्र जनपदशब्दात् इत्यस्य अतीव तत्र सरलतया विग्रहः उच्यमानः वर्तते प्रथमावृत्तिकारेण। किं कथयति? जनपदं शब्दयति इति जनपदशब्दः। एवं खलु? तस्मिन् अर्थे कश्चन अत्र प्रत्ययः क्विप् इत्यादि प्रत्ययः कृतः स्यात्, अथवा जनपदशब्द इत्यस्य नामधातुत्वं किमपि स्वीकृतं स्यात्। भवतु नाम जनपदं शब्दयेति इति जनपदशब्दः, तस्मात् जनपदशब्दात् नाम जनपदवाचकः शब्दः इति अर्थः वस्तुतः। भवतु नाम व्याख्यातारम् अनुसरामः, ततः परं सूत्रार्थमपि द्रक्ष्यामः। किं कथयति? जनपदो देशः। जनपदः नाम देशः इति। देशशब्दश्च बहुषु अर्थेषु भवति, एवं खलु? कस्यचित् स्थानविशेषस्य नामपि देशः भवितुम् अर्हति। जनपदशब्दः अपि देशवाचकः भवितुम् अर्हति। तदेव कथयति अग्रे, तद्वाचकशब्दः नाम जनपदवाचकशब्दः यः वर्तते जनपदशब्दः भवति। जनपदवाचकः शब्दः जनपदशब्दः। एवम् उत्तरपदलोपः अपि अत्र ज्ञातुं शक्यते। भवतु नाम तथा भूतः यः क्षत्रियवाचकशब्दः, अत्र अवधानं कर्तव्यं। नाम जनपदवाचकः यः शब्दः सः एव शब्दः क्षत्रियवाचकशब्दोऽपि यदि अस्ति, अवगम्यते किल? एक एव शब्दः जनपदवाचकोऽपि वर्तते क्षत्रियवाचकोऽपि वर्तते। अतः तथा भूतः क्षत्रियवाचकशब्दः यः वर्तते तस्मात् इति। तस्मात् अर्थात् जनपदशब्दात् इति, नाम जनपदवाचकात् शब्दात्। कीदृशात् जनपदवाचकात् शब्दात्? यः जनपदवाचकशब्दः क्षत्रियवाचकोऽपि वर्तते इत्यर्थः। समीचीनं। फलितमाह। किं कथयति तत् पश्यन्तु। नाम सूत्रार्थं जनपदक्षत्रिययोरिति मूले पश्यन्तु।
जनपदक्षत्रिययोः वाचकात् नाम जनपदार्थेऽपि सः शब्दः प्रयुज्यते, क्षत्रियार्थेऽपि यः शब्दः प्रयुज्यते तादृशात् शब्दात्, इतोपि सरलतया कथयामि, जनपदवाचकोऽपि यः शब्दः वर्तते स एव शब्दः यदि क्षत्रियवाचकोऽपि अस्ति तर्हि तादृशात् शब्दात् ऐ स्यात्, नाम ऐ इति प्रत्ययः भवति। कस्मिन् अर्थे? अपत्यार्थे इति। तत्र उदाह्रियते ऐक्ष्वाक इति। सम्यक्। एतत् सूत्रं जनपदशब्दात् क्षत्रियादञ् इति सूत्रम् अस्माभिः पूर्वं स्मृतं वर्तते दाण्डिनायन इत्यादि सूत्रपठनवेलायां। तच्च सूत्रम् अत्र इदानीं पुनः अस्माभिः स्म्रियमाणं वर्तते। सम्यक्। अतः तत्र उदाहरणं साधनीयं वर्तते अस्माभिः। ऐक्ष्वाकः, यद्यपि पाञ्चालः, वैदेहः इत्यादीनि अपि उदाहरणानि तत्र साधितानि वर्तन्ते वृत्तिकारेण, तानि वयं पश्चात् द्रक्ष्यामः। भवतु। तत्र रूपस्य सिद्धिं कुर्मः। तत्र किं कथयति आदौ? एषः किं कथयन्नस्ति? दाण्डिनायन इति सूत्रे निपातनाट्टिलोपः, एतस्याः पङ्क्तेः प्रक्रियायाम् अग्रे प्रयोजनं स्यत्स्यति। तत्र इक्ष्वाकु इति शब्दः, सः शब्दः क्षत्रियवाचकः अपि वर्तते, वंशवाचकः जनपदवाचकः अपि वर्तते। जनपदवाचकोऽपि वर्तते, क्षत्रियवाचकोऽपि वर्तते। जनपदश्च देशः इति व्याख्यात्र पूर्वमुक्तमेव। सम्यक्। अतः अत्र इक्ष्वाकु यः देशः अथवा प्रदेशः, अपि च यः राजा, तस्य अपत्यं पुमान् इत्यस्मिन् अर्थे। इदानीं देशपक्षे अपत्यार्थः कथं गम्यते इति तु अग्रे चर्चा अत्र करिष्यते। अत्र महती चर्चा अस्ति अग्रे, परन्तु सद्यः अत्र इक्ष्वाकोः अपत्यं पुमान् इति विग्रहं वयं जानीमः। सम्यक्। तर्हि इक्ष्वाकोः अपत्यं पुमान् इत्यस्मिन् अर्थे इक्ष्वाकु इत्यस्मात् शब्दात्, जनपदशब्दात् क्षत्रियादञ् इत्यस्मात् सूत्रात् ऐ इति प्रत्ययः विधातव्यः। सम्यक्। इक्ष्वाकु सम्यक्। ततः आदिवृद्धिः ऐक्ष्वाकु, यथा ऐ इति ङित् अस्ति, अतः ऐक्ष्वाकु इदानीम् अत्र ओर्गुणः इत्यनेन इक्ष्वाकु इत्यत्र ककारोत्तरवर्ती यः उकारः तस्य स्थाने गुणः प्राप्तः भवति। एवं खलु? तथा चेत् ऐक्ष्वाको पुनः अवादेशे सति ऐक्ष्वाकव सुप्रत्ययः सस्य ऋत्विसर्गः सति ऐक्ष्वाकवः इति अनिष्टः प्रयोगः स्यात् प्रथमाविभक्तेः एकवचने। प्रयोगः कः अपेक्षितः? ऐक्ष्वाकः। तदेव व्याख्याता अपि अनेनैव क्रमेण गच्छन्नस्ति, अथवा वयमपि व्याख्यातुः क्रमेण गच्छन्तः स्मः इति वा वदामः। किं पश्यन्तु, इक्ष्वाकुर्नामदेशः, राजा च नाम राजा अपि वर्तते। तस्य राज्ञः अपत्यम् इति विग्रहे ऐ अणोपवादः, ऐम् अणः अपवादः वर्तते। वस्तुतः अणापि तदेव लभ्यते यद् अया लभ्यते, परन्तु स्वरे विशेषः, अत्र ङित् स्वरः अपेक्षितः। अतः कथयति, ओर्गुणं बाधित्वा दाण्डिनायन इति सूत्रे निपातनात् उकारस्य टेर्लोपः। सम्यक् पठितं खलु? तत्र दाण्डिनायन, हस्तिनायन, अथर्वणिक, जैह्माशिनय, वाशिनाय, निभ्रौण, हत्य, दैवत्य, सारवैक्ष्वाक अत्र पठितम्। ऐक्ष्वाक, मैत्रे, हिरण्मयानि, इदञ्च सूत्रम् अस्माभिः सविस्तरं पूर्वं पठितम् अस्ति, भवन्तः स्मरेयुरेव। समीचीनं। भवतु।
एवञ्च तत्र इदमपि सिद्धं भवति, नाम टिलोपः क्रियते, ओर्गुणः न भवति, नाम ओर्गुणं प्रबाध्य टिलोपः प्रवर्तते। अतः ऐक्ष्वाक् ऐक्ष्वाक सुप्रत्ययः सस्य रुत्वे विसर्गे सति ऐक्ष्वाकः इति रूपं सिद्धं भवति। समीचीनम्। ततः अग्रे किम् उक्तवान्? द्विवचने ऐक्ष्वाकौ कथयति, द्विवचने ऐक्ष्वाकौ इति रूपं भवति, यथा रामौ इति भवति। अग्रे कथयति बहुवचने तु लुग्वक्ष्यते इति बहवः, बहुवचने तु अत्र लुकः विधानं करिष्यते, वक्ष्यते, अग्रे वक्ष्यते। बहुवचने तु तत्र इक्ष्वाकवः इत्येव रूपम् अग्रे अस्माभिः ज्ञातं भविष्यति। तद्राजस्य बहुषु तेनैव स्त्रियाम् इत्यत्र ते तद्राजाः इति, अपि च तद्राजस्य बहुषु तेनैव स्त्रियाम् इति च सूत्रं पठित्वा सः विषयः अस्माकं स्फुटः भविष्यति। समीचीनं। सद्यः सूत्रस्य इदम् उदाहरणम् अस्माभिः अत्र दृष्टम्। अन्यानि अपि उदाहरणानि अत्र सन्ति, यथा पञ्चालस्य अपत्यं पाञ्चालः, विदेहस्य अपत्यं वैदेहः। यथा पञ्चालशब्दः देशवाचकोऽपि राजवाचकोऽपि, एवमेव विदेहशब्दः देशवाचकोऽपि राजवाचकोऽपि। अतः तदुदाहरणद्वयम् अपि वृत्तौ दृश्यते। तादृशम् एव उदाहरणं किञ्चन अत्रापि अग्रे वक्ष्यते, आगच्छदस्ति, परन्तु ततः पूर्वं कश्चन विशेषः अत्र अस्माभिः पठिष्यते अधुना। स च विशेषः एतत् सूत्रसम्बद्ध एव, अग्रे च पठिष्यमाणव्यवस्थासम्बद्धः। इतः वस्तुतः एतत् सूत्रं यदस्माभिः आरब्धं, किं जनपदशब्दात् क्षत्रियादञ् इत्यतः अयादयः केचन प्रत्ययाः तद्राजसंज्ञकाः भवन्ति इति अपि काचित् विशिष्टा व्यवस्था। ते तद्राजाः इति सूत्रपठनसमये अस्माभिः ज्ञास्यते। अतः पठिष्यमाणविषयस्य व्यवस्थापकं प्रकृते च अर्थविशेषस्य प्रतिपादकं वार्तिकं किञ्चन अस्माभिः अधुना अत्र पठिष्यते। तच्च वार्तिकम् इत्थं भवति। क्षत्रियसमानशब्दात् जनपदात् तस्य राजन्यपत्यवत् इति। तत्र क्षत्रियसमानशब्दात् इति एकं पदं भवति वार्तिकस्य, प्रथमं पदं। पञ्चमी विभक्तेः एकवचनान्तं भवति। जनपदात् इति द्वितीयं पदं भवति। इदमपि पञ्चमी विभक्तेः एकवचनान्तं भवति। तस्य इति तृतीयं पदं भवति। तच्छब्दस्य षष्ठीविभक्तेः एकवचनान्तं भवति। राजनि इति सप्तमी विभक्तेः एकवचनं भवति राजन् इति शब्दस्य। अपत्यवत्, अपत्येन तुल्यम्, अपत्यवत् वतिप्रत्ययः अत्र भवति, वतिप्रत्ययान्तता अत्र भवति। अतः इदम् अव्ययं भवति। एवं रीत्या पदच्छेदः वर्तते वार्तिकस्य। तत्र क्षत्रियसमानशब्दात् अत्र विग्रहः कथं ज्ञातव्यः इति चेत् तत् भवन्तः जानन्तु। समानः शब्दः यस्य जनपदस्य, सः समानशब्दः भवति। कः सः? जनपदः एव। बहुव्रीहिः अत्र वर्तते। आदौ समानशब्दः इत्यस्य विग्रहः कर्तव्यः। तत्त्वबोधिनी यदि भवतां हस्ते अस्ति तर्हि तत्त्वबोधिनी कारेण प्रदर्शितं विग्रहं पश्यन्तु। यदि नास्ति तर्हि शृण्वन्तु। अतीव सरलतया तेन विग्रहः उक्तः वर्तते। समानः शब्दः यस्य जनपदस्य, सोऽयं समानशब्दः कः? जनपदः इत्यर्थः। कथयति
क्षत्रियेण समानशब्द क्षत्रियसमानशब्दः खलु क्षत्रियेण समानशब्द क्षत्रियसमानशब्दः तस्मात् नाम समानशब्दक्षत्रियसमानशब्दः कीदृशः यः क्षत्रियेण तुल्यतां भजते इति तस्मात् क्षत्रियसमानशब्दात् इति तस्य क्षत्रियसमानशब्दः यः वर्तते तस्मात् इति अर्थः ग्राह्यः यतः पञ्चमी अस्ति खलु प्रथमे पदे क्षत्रियसमानशब्दात् जनपदात् इति नाम अर्थः इदानीम् अत्र बालमनोरमाम् अनुसरन्तु अर्थम् अवगन्तुं किं कथयति क्षत्रियवाचकशब्देन समानशब्दः जनपदवाचकः नाम क्षत्रियवाचकः यः शब्दः वर्तते तेन शब्देन समानशब्दः कः जनपदवाचकः यदि कश्चन वर्तते तादृशः जनपदवाचकः शब्दः यः क्षत्रियवाचकशब्देन समानशब्दः नाम समानतां भजते तस्मात् षष्ठ्यन्तात् एवं खलु राजनि अर्थे नाम राज्ञः अर्थः अत्र अपेक्षितः वर्तते नाम राजार्थः अत्र गम्यमानः स्यात् इति राजनि अर्थे अपत्यवत् प्रत्ययाः भवन्ति नाम अपत्यवदेव प्रत्ययाः भवन्ति इत्यर्थः नाम जनपदवाचकात् शब्दादपि अपत्यवत् प्रत्ययाः भवन्ति इति अपत्यार्थे तु भवन्ति एव परन्तु कस्मिन् अर्थे तत्र अन्यः अर्थः योज्यते राजनि अर्थे नाम अस्य जनपदस्य अयं यः राजा वर्तते सः समग्रस्य जनपदस्य अपत्यवत् वर्तते इत्यस्मिन् अर्थे अपि तत्र प्रत्ययाः भवन्ति सम्यक् सूत्रे पश्यन्तु तत्र किमुक्तं जनपदशब्दात् क्षत्रियात् इति उच्यते नाम जनपदवाचकः यः शब्दः सः क्षत्रियवाचकः अपि यदि अस्ति तर्हि अञ इति प्रत्ययः भवति अपत्ये सम्यक् अत्र क्षत्रियशब्दः पूर्वं परिगणितः अस्ति एवं खलु नाम क्षत्रियवाचकशब्देन यः समानशब्दः जनपदवाचकः यद्यपि सूत्रे उक्तस्य विषयस्य अस्मिन् उक्ते विषयस्य च समानता अस्ति तथापि किमर्थमिदं वार्तिकं तद् ज्ञास्यते अचिरेण कथयति क्षत्रियवाचकशब्देन समानशब्दः व्याख्यां पश्यन्तु पुनः क्षत्रियवाचकशब्देन समानशब्दः जनपदवाचकः तस्मात् षष्ठ्यन्तात् नाम तादृशात् षष्ठ्यन्तात् राजनि अर्थे तत्र उपरि पश्यन्तु वार्तिके किमुक्तं तस्य राजनि अपत्यवत् तस्य अपत्यं नाम तस्यापत्यम् अर्थः स एव अस्ति परन्तु राजार्थे गम्यमाने अपत्यवत् एव प्रत्ययः भविष्यति नाम क्षत्रियवाचकशब्दः यः वर्तते नाम क्षत्रियसमान नाम क्षत्रियवाचकशब्देन साम्यं भजते यः जनपदवाचकः शब्दः तादृशजनपदवाचकात् शब्दात् राजनि अर्थे गम्यमाने अपत्यवत् प्रत्ययाः भवन्ति इत्युच्यते समीचीनम् नाम अपत्यार्थस्तु तत्र वर्तते एव परन्तु राजा वस्तुतः तत्र अवगतः भविष्यति इति जनपदस्य कस्यचित् सः यः राजा वर्तते सः तस्य जनपदस्य अपत्यवत् अस्ति इति अर्थः समीचीनं सूत्रेण किमुक्तं पश्यन्तु भेदः स्फुटीकर्तव्यः जनपदक्षत्रिययोर्वाचकात् इति एवं खलु तत्र व्याख्यायां पश्यन्तु तद् नाम जनपदवाचकशब्दः नाम जनपदोदेशः तद्वाचकशब्दः जनपदशब्दः तथा भूतः यः क्षत्रियवाचकशब्दः तस्मात् इति
अत्र क्षत्रियवाचकात् शब्दात् अपत्यार्थे ऐ प्रत्ययः, परन्तु एतेन किमुच्यमानं वर्तते, क्षत्रियसमानशब्दात् यदि नाम क्षत्रियवाचकस्य समानशब्दः कश्चन यदि जनपदवाचकः शब्दः वर्तते तर्हि तस्मात् अपत्यवत् प्रत्ययः भविष्यति, परन्तु तेन राजार्थः अस्माभिः अवगन्तव्यः, नाम राजार्थे तद्भवति इत्यर्थः। समीचीनम्। अतः तत्र पञ्चालानां राजात् पाञ्चालः इति अग्रे साधयिष्यते, परन्तु ततः पूर्वम् अन्यदपि अत्र किमपि कश्चन मुख्यः विषयः अस्ति उच्यमानः, सः अस्ति ज्ञातव्यः। किं कथयति तत् पश्यन्तु। आदौ मूलस्य अग्रिमां पङ्क्तिं प्रति अवतरणिकां बध्नाति व्याख्याता, तत् पठामः। वार्तिकम् एतत् सूत्रसिद्धार्थकथनपरं, नाम सूत्रेण अपि तादृशः यः अर्थः, सः अर्थः वस्तुतः उक्तः भवति। किमुक्तं तत्र सूत्रे? जनपदक्षत्रिययोः वाचकात् ऐ इति स्यात् अपत्ये। तत्र किञ्चित् कश्चन अर्थः वार्तिकेन अतिरिक्तः योजितः वस्तुतः। किं नाम क्षत्रियवाचकशब्देन साम्यम् अस्ति यस्य जनपदवाचकशब्दस्य, तस्मात् शब्दात् अपत्यार्थे प्रत्ययः भवति, नाम अपत्यवत् प्रत्ययः भवति, परन्तु साक्षात् अपत्यार्थ एव न, राजार्थोऽपि तत्र वर्तते इत्यर्थः। अतः इदानीं यदुदाहरणमस्माभिः साधनीयम् एवं खलु, सः अपत्यार्थेऽपि वर्तते पुनः राजार्थेऽपि वर्तते इत्यर्थः। नाम कस्यचित् जनपदविशेषस्य राजा सः भविष्यति, परन्तु प्रत्ययः अपत्यवत् भविष्यति इति एव भेदः। अर्थे कश्चन भेदः वर्तते, सूक्ष्मः एव भेदः। सः राजा, परन्तु अत्र प्रत्ययः अपत्यवदेव भवति इति। अपत्यवत् प्रत्ययाः राजार्थे अत्र ज्ञेयाः। तर्हि किमुक्तवान्? वार्तिकमेतत् सूत्रसिद्धार्थकथनपरं, सूत्रेण यः अर्थः सिद्धः भवितुम् अर्हति वस्तुतः, अथवा सिद्धः भवत्येव, तस्य एव कथनमेतेन उच्यते इत्याह। तत्र कथयति तद्राजमिति, नाम किञ्चित् अत्र सूक्ष्मः भेदः अथवा कश्चन सूक्ष्मः सिद्धान्तः अस्माभिः एतद्वार्तिकेन ज्ञातव्यः भवति। तद्विषये कथयति। किं तद्राजमिति? मूले पश्यन्तु। तद्राजम आचक्षाणः तद्राजः इत्यन्वर्थसंज्ञा सामर्थ्यात्। तद्राजम् आचक्षाणः तद्राजः भवति। अस्माभिः अग्रे एका संज्ञा पठिष्यते। किं? ते तद्राजाः। तेन तद्राजसंज्ञा उच्यते। केन? जनपदशब्दात् क्षत्रियादि इत्यतः अयादयः ये प्रत्ययाः इदानीम् अग्रिमैः कतिपयैः सूत्रैः अस्माभिः ये पठनीयाः वर्तन्ते, जनपदशब्दात् क्षत्रियादि साल्वे गान्धारिभ्यां च द्वयं मगधकलिङ्गसूरमसादन् वृद्धेत् कोसलाजादान्यं कुरुनादिभ्योऽन्यः साल्वावयवप्रत्यकृतकूटाश्मकादीन्। एतैः सूत्रैः ये प्रत्ययाः उच्यन्ते तेषां तद्राजसंज्ञा विधास्यते अग्रे। समीचीनं। तर्हि तदेव कथयन्नस्ति व्याख्याता। जनपदशब्दात् इत्यादिविहितानां, नाम इत्यादिभिः सूत्रैः विहितानाम् अयादीनां, नाम अयादीनां प्रत्ययानां तद्राजसंज्ञा विहिता। केन? ते तद्राजाः इति। क्व विहिताः? तत्र अत्रैव अग्रेव सूत्रमागमिष्यति अचिरेण एव, ते तद्राजाः इति। तत्र
साल्वावेव प्रत्ययग्रथकलगूढाश्मकादीनि इत्यस्मानन्तरम् अस्माभिः सूत्रम् अत्रैव पठिष्यते चतुर्थाध्याये एव ते तद्राजाः। तर्हि जनपद इत्यतः आरभ्य इति सूत्रादारभ्य साल्वावयव इति सूत्रं यावत् ये प्रत्ययाः पठिताः ते तद्राजसंज्ञकाः भवन्ति। समीचीनं। तद्राजसंज्ञा विहिता ते तद्राजाः इति। अग्रे कथयति प्रत्ययानां तद्राजत्वं तद्वाचकत्वात् गौणत्वम् इति। नाम प्रत्ययानां तद्राजत्वं तद्वाचकत्वात् गौणं। नाम अत्र प्रत्ययार्थः भावः कः? प्रत्ययार्थः यः वर्तते सः न प्रधानः। प्रकृते तु तद्राजसंज्ञा या विशिष्टा कृता वर्तते तस्याः संज्ञायाः प्राधान्यं वर्तते। नाम एते प्रत्ययाः वस्तुतः अपत्यार्थे भवन्ति इति खलु तस्यापत्यम् इति अनुवर्तते वा न वा? परन्तु साक्षात् अपत्यार्थे एते प्रत्ययाः न। कुतः? एतेषां तद्राजसंज्ञाविधानसामर्थ्यात्। तद्राजार्थे एते प्रत्ययाः भवन्ति। तद्राजसंज्ञा तत्र तद्राजशब्दस्य च कः अर्थः तद् कथयति अग्रे। एवञ्च तद्राजवाचकास्तद्राजाः इति अन्वर्थसंज्ञा एषा। नाम एषा अन्वर्थसंज्ञा वर्तते का? तद्राजसंज्ञा। तस्य राजा तद्राजः अथवा तेषां राजा तद्राजः इति भवति। तर्हि अस्मिन् अर्थे एते अयादयः केचन प्रत्ययाः विधीयन्ते इत्यर्थः। कथयति न तु टिघुभादिवत्। नाम टिसंज्ञा यथा विधीयते घुसंज्ञा इति विधीयते, भ इति संज्ञा विधीयते, तद्वत् अवयवार्थरहिता। नाम तत्र तासां संज्ञानां कासां टि घु भ इत्यादीनां संज्ञानां ये अवयवाः नाम तेषु ये भवन्ति ट अथवा इ टि। तर्हि ट इति एकः अवयवः, इ इति अपरः अवयवः, तेषां यः कोऽपि अर्थः न भवति। तथा अवयवार्थराहित्यं नास्ति अस्याः संज्ञायाः। अस्याः तु अन्वर्थसंज्ञात्वं वर्तते। अतः एव महासंज्ञा कृता तद्राजा। अन्यथा लघ्वीमेव काञ्चित् संज्ञां करोति स्म यदि प्रयोजनविशेषः अत्र न विवक्षितः वर्तते। एवं खलु? कथयति तथा च अयादिप्रत्ययानां नाम इति जनपदशब्दात् क्षत्रियादि इत्यतः आरभ्य एतेषां प्रत्ययानां तद्राजसंज्ञकानां नाम ये तद्राजसंज्ञकाः एते सन्ति राजवाचकत्वमपि विज्ञायते। नाम एतेषां राजवाचकत्वम् अपि अस्ति इति। राजनि अपि वाच्ये किं राजवाचकत्वमपि विज्ञायते इति। नाम इति एकः अर्थः। राजन्यपि वाच्ये ते भवन्ति इति विज्ञायते इत्यर्थः। अर्थात् राजार्थं नाम राजा कथनीयः, राजा इत्यस्मिन् अर्थे अपि एते प्रत्ययाः भवन्ति इति विज्ञायते इत्यर्थः। कुतः? तद्राज इत्यस्य अन्वर्थसंज्ञात्वात्। तदेव मूले उक्तं किं? तद्राजम् आचक्षाणः तद्राजः इति। नाम तद्राजशब्दस्य अर्थः कः? तद्राजम् आचक्षाणः। आचक्षाणः नाम तद्राज इति अर्थं कथयन् आचक्षाणः चक्षिं व्यक्तायां वाचि इति तत्र धातुः भवति। नाम अर्थात् समन्तात् कथयति अर्थम् अथवा कथयन् अस्ति इति आचक्षाणः शत्रन्तप्रयोगः एषः। एवं खलु? अतः तद्राजम् आचक्षाणः तद्राजः इति अन्वर्थसंज्ञा। नाम अन्वर्थसंज्ञा एतेषां विहिता वर्तते। केषाम्? अयादिप्रत्ययानां। का संज्ञा? तद्राजसंज्ञा। नाम एते प्रत्ययाः न केवले अपत्यार्थे एव भविष्यन्ति परन्तु राजनी अर्थे अपि भविष्यन्ति। तर्हि जनपदशब्दात् नाम जनपदवाचकः शब्दः कश्चन क्षत्रियवाचकोऽपि अस्ति। ततः एते अयादयः ये प्रत्ययाः ते केवले अपत्यार्थे एव न परन्तु राजनी अर्थे अपि भविष्यन्ति। तत्तत् जनपदस्य राजा अथवा तत्तत् क्षत्रियवाचकस्य अपत्यम्
प्रत्ययस्तु अपत्यवदेव भविष्यति इति आहत्य वार्तिकस्य प्रयोजनम् अत्र ज्ञातव्यम्। एतेन अर्थस्फोरणमेव कृतं वर्तते इति अभिप्रायः। एतेन वार्तिकेन अर्थस्य स्पष्टता एव कृता वर्तते। यद्यपि ते तद्राजाः इत्यनेन यः अर्थः उच्यते तस्य अर्थस्य स्पष्टता एतेन वार्तिकेन क्रियमाणं वर्तते। एवमेव क्षत्रियवाचकः शब्दः यः वर्तते तत्समानः यः जनपदवाचकः शब्दः वर्तते। तस्मादपि तद्राज अर्थे नाम तस्य राजा तद्राजः नाम राजार्थे अपि अत्र प्रत्ययाः अस्माभिः बोद्धव्याः इति तद्राज इति या अन्वर्थसंज्ञा अग्रे वक्ष्यते ते तद्राजाः इत्यनेन तया अन्वर्थसंज्ञया एषः विषयः परिज्ञातः भवति इत्यर्थः। एवम् इति अत्र प्रकृते वार्तिकस्य कश्चन प्रयोजनम् इदं भवति यत् एतेन जनपद इत्यतः पठ्यमानस्य तद्राज प्रकरणस्य तद्राज संज्ञाविधायकानां प्रत्ययानां वा अर्थस्फोरणं किञ्चित् अस्माकं कृते कृतं। नाम अपत्यार्थः एव अत्र सर्वथा नास्ति, परन्तु अपत्यवत् प्रत्ययाः अत्र भिन्नार्थे अपि भवन्ति। स च अर्थः अत्र राजार्थः ग्राह्यः। अत एव अत्र इदानीं पञ्चशैः सूत्रैः अस्माभिः तद्राजसंज्ञकाः प्रत्ययाः पठनीयाः अग्रे सन्ति। एतावान् विशेषः कश्चन एतद्वार्तिकगतः वर्तते। अग्रे वयम् अत्र प्रदत्तम् उदाहरणं साधयिष्यामः। तदुदाहरणं संसाध्य अग्रिमाणि वार्तिकानि अग्रिमाणि च सूत्राणि पठिष्यामः। अद्य तावत् अत्रैव भवति विरामः। मुनित्रयीं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अपत्याधिकारप्रकरणस्यास्य 29 पाठः समाप्तिं गतः। मिलामः अग्रिमे पाठे। नमः सर्वेभ्यः श्रोतृभ्यः।